तत्र पश्यतु चक्षुः विषयः चक्षुः विषयः इत्यर्थे भी विषय शब्दस्य इन्द्रिय तत्र पश्यतु चक्षुः विषयः रूपमिति क्वचित् अन्यत्र अवृत्तो वर्तते पुनः पश्य यथा मत्स्यानां मत्स्यानां विषयो जलमिति तदपि अस्ति अन्यत्र नास्ति इति गम्यते प्रकृते तु देवदत्त विषय अनुवाको इति वदन्ति अत्यन्त परिशीलिते वर्तते तत्र विषय शब्देन अत्यन्त परिशीलिते अर्थे अवगते सति अनुवागादि व्यावृत्ति अर्थं देशग्रहणम् अर्थात् ये एतत् सर्वं अयं विषय शब्दः भिन्न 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 अर्थे भवति तत्र एकः अर्थः अस्ति अत्यन्त परिशीलितः तर्हि अत्यन्त परिशीलितार्थं स्वीकरोति चेदपि तत्र पुनः अतीव भवितुम् अर्हति तेन कारणेन तस्य विवरणार्थम् आचार्यः देशे इति अपि उक्तवान् एवम् अत्यन्त प्रसिद्धे देशे गम्यमाने अनादयः प्रत्ययः स्युः इति अर्थः इति एतस्य सारांशः अत्यन्त प्रसिद्धे देशवाचके देशे गम्यमाने अनादयः प्रत्ययः भवन्ति यदा उदाहरणं शिबीनां विषयः देशः शिबीनां विषयः देशः इति उदाहरणं किं शैबः शिबीनां विषयः देशः शिबि महाभारते उशीनरः इति प्रदेशः उशीनरः तद्वस्तुतः शिबीनां प्रदेशः उशीनरः तत्र शिबिम् इति अस्ति तत्र तेषां स्थानं पञ्जाब मध्ये अस्ति यद् सर्वम् इदानीं शिब शिबि इति शब्दात् अण्प्रत्ययः शिबि इति शब्दात् अण्प्रत्ययः नकारस्य लोपे शिबि आ आदिवृद्धि शैबि आ आदिवृद्धि भवति शैबि आ यस्य इति च इति इकारलोपः शैब इ शैबि क्षम्यतां शैब अण्प्रत्ययः इन् आगतं मुखे पूर्वम् इन् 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 इति कृत्वा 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 इदानीमपि इन्नेव मुखे आगतम् अण् अस्ति शिबि शिबि अण् शिबि आ आदिवृद्धि शैबि आ यस्य इति च इति इकारलोपः शैब आ शैब सुप्रत्यये ऋत्वे विसर्गे शैबः इति प्रदेशः अर्थात् शिबीनां विषयः विषयः इत्युक्ते देशः अत्र विषयः इति देशः शिबीनां विषयः देशः इत्यर्थे शैबः इति देशे इति किमर्थम् इति प्रश्नः देशे इति किमर्थं तत्र तदेतावत्पर्यन्तं मया सम्पूर्णं प्रतिपादितं तस्य देशे इति शब्दस्य प्रयोजनं नाम देवदत्तस्य विषयः इत्यादि तत्र अनुवाकः इत्यादि अर्थः भवति तत्र देवदत्तस्य विषयः इत्यर्थे देवदत्तशब्दात् किं न भवति देवदत्तशब्दात् अण् न भवति किमर्थं न भवति अत्र अनुवाकः इति विषयः देशवाचकत्वं नास्ति यत्र देशवाचकत्वं भवति तत्रैव अस्य सूत्रस्य प्रवृत्ति तत्रैव अणादिप्रत्ययाः भवन्ति यत्र यत्र देशवाचकत्वं नास्ति तत्र अस्य सूत्रस्य प्रवृत्तिः मा भवतु इति कृत्वा सूत्रे किं देशः इति आचार्यस्य प्रयोगः तेन कारणेन अत्र पश्यतु देवदत्तस्य विषयः किमस्ति अत्र विषयः अनुवाकः अस्ति न तु देशः न तु देशः तेन कारणेन देवदत्तस्य अनुवा विषयः इत्यर्थे देवदत्तशब्दात् अण्प्रत्ययः न भवति इत्यर्थः देवदत्तस्य विषयः इति दैवदत्तम् इति शब्दः दैवदत्तः इति प्रयोगः न भवति
दैवदत्तः इति प्रयोगः न भवति किमर्थं तत्र किं नास्ति देशवाचकत्वं नास्ति इति अर्थः यत्र देशवाचकत्वं भवति तत्रैव एते प्रत्ययाः भवन्ति अन्यत्र न भवति इति अर्थः राजन्यादिभ्यो बुञ्ञ राजन्यादिभ्यो बुञ्ञ राजन्यादिभ्यो बुञ्ञ इति तत्र विषयः देशे विषयो देशे इति अनुवर्तते तस्य विषयो देश इत्यर्थे राजन्यादिभ्यः षष्ठ्यन्तेभ्यः वुञ्ञ स्यात् इत्यर्थः वुञ्ञ प्रत्ययः भवति राजन्यादिभ्यः राजन्यादि गणः अस्ति राजन्यादिगणः अस्ति गणपाठे राजन्य आमृत बाभ्रव्य शालङ्कायन दैव दैवयातव तदनन्तरं जालन्धरायण इत्यादि भिन्न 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 शब्दाः भवन्ति तेभ्यः शब्देभ्यः किं भवति तेषां देशः इत्यर्थे तस्य देशः तस्य विषयः इत्यर्थे किं भवति वुञ्ञ प्रत्ययः भवति अणः अपवादः वुञ्ञ प्रत्ययः स्यात् इत्यर्थः अणः अपवादः उदाहरणं राजन्यकः इति शब्दः राजन्यकः इति शब्दः राजकुमाराणां राजन्यानां विषयः देशः राजन्यो नाम राजकुमारः राजन्यानां देशः राजन्यानां विषयो देशः इत्यर्थः राजन्यशब्दात् वुञ् प्रत्ययः अनेन सूत्रेण राजन्यशब्दात् वुञ् प्रत्ययः राजन्य वु युवरनाकौ इति सूत्रेण अक आदेशः राजन्य अक राजन्य अक यस्येति च इति अकारलोपः राजन्य अक राजन्यक राजन्य अक राजन्यक सुप्रत्ययऋते विसर्गे राजन्यकः इति शब्दः इत्युक्ते राजन्यानां विषयः देशः इत्यर्थे राजन्यकः इति शब्दः प्रत्ययद्वयं विधीयते अग्रिमे सूत्रे सूत्रं पठतु भौरिक्याद्यैषु कार्यादिभ्यो विदल्भक्तलौ इति सूत्रम् प्रत्ययद्वयमस्ति किञ्चित् विचित्रप्रत्ययौ विधल् भक्तल् इति प्रत्ययद्वयम् किं किमस्ति प्रत्ययद्वयं किमस्ति एकः प्रत्ययः विधल् अपरः प्रत्ययः भक्तल् इति प्रत्ययः तल् प्रत्ययं वयं तु दृष्टवन्तः एतत् किञ्चित् भिन्नं विधल् इति प्रत्ययः भक्तल् इति प्रत्ययः भौरिक्य भौरिक्याद्यैः भौरिक्याद्यैः ऐषु कार्यादिभ्यः गणद्वयम् भौरिकी आदिशब्देभ्यः विधल् प्रत्ययः भवति ऐषुकारी इत्यादिभ्यः शब्देभ्यः गणपाठः अस्ति भौरिकी इति गणः ऐषुकारी इति गणः भौरिकीगणात् विधल् प्रत्ययः भवति तेषां देशः इत्यर्थे तस्य देशः इत्यर्थे
तस्य विषयः देशः ऐशुकारी इति गणपठित शब्देभ्यः भक्तल इति प्रत्ययः भवति तेषां निवासः अन्य तेषां देशः इत्यर्थे विधले भक्तले भौरिकी भौलिकी चौपयता इत्यादि शब्दाः भवन्ति काणेय वाणिजग ऐशुकारी सारस्यायन सारसायन चांद्रायण द्व्याक्षायण व्याक्षायण औडायन नौलानय खाडायन दासमित्री दासमित्रायण शौद्रायण दाक्षायण इत्यादि शब्दाः भवन्ति कुतः ऐशुकारी गणः ऐशुकारी गणः इति भवति इति गणद्वयम् प्रथमगणात् भौरिक्यादि गणात् विधल् ऐशुकारी इत्यादि गणात् भक्तल् इति भवति भौरिकीणां विषयः देशः भौरिकी भौरिकी विधम् इति अस्ति भौरिकीणां विषयः देशः भौरिकी विधम् बंगालप्रदेशे बंगालस्य समतटे दक्षिणबंगाल इति वदन्ति दक्षिणबंगप्रदेशः दक्षिणबंगप्रदेशस्य भौरिकी इति नाम भौरिकी इत्युक्ते दक्षिणबंगप्रदेशः भौरिकी तत्र समुद्रगुप्तस्य कालखण्डे तस्य कालस्य स्तंभलेखेषु यत् दृश्यते इति दृश्यते अत्र भौरिकी त्रयी कथं भवति भौरिकी इति शब्दः भौरिकीणां विषयः देशः इति विग्रहवाक्यं भौरिकीणां विषयः देशः इति भौरिकीणां विषयः देशः भौरिकी शब्दः तस्मात् विधल् प्रत्ययः विधल प्रत्यय लकारस्य लोपः विध भौरिकी विध भौरिकी विध भौरिकी विध भौरिकी विध अभवत् भौरिकी विध इति सुप्रत्ययमादेशे पूर्वरूपे भौरिकी विधम् इति एवमेवं तस्मिन् गणे अन्यः कश्चन शब्दः अस्ति भौलिकी शब्दः भौलिकी समानमस्ति रलयोर अभेदः भौरी भौलिका समानं भौलिकीनां विषयः देशः इत्यर्थे भौलिकीनां विषयः देशः इत्यर्थे भौलिकी शब्दादपि एवमेव विधल् लोपः तर्हि भौलिकी विध इति प्रातिपदिकं सुप्रत्यये अमादेशे पूर्वरूपे भौलिकी विधम् इति ऐशुकारिगणस्य अपि उदाहरणं पश्यामः ऐशुकारि अर्थात् कुरुप्रदेशः कुरुजनपदमस्ति कुरुजनपदम् तत्र इसुकारः अथवा इषुकारो नाम कश्चन नगरविशेषः इषुकारः इति कुरुजनपदे कश्चन नगरविशेषः अस्ति एवं तस्य ऐषुकारी इति शब्दः आगतः तस्मात् एवं ऐषुकारी
अर्थात किमस्ति ऐषुकारी इत्युक्ते किमस्ति ऐषुकारीणां विषयः देशः ऐषुकारीणां विषयः देशः इत्यर्थे ऐषुकारी शब्दात् भक्तल प्रत्ययः भक्तल प्रत्ययः भक्तल ऐषुकारी भक्त ऐषुकारी भक्त पूर्ववत् ऐषुकारी भक्त सुप्रत्ययमादेश ऐषुकारी भक्तम् इति सारसायन भक्तम् इत्यपि अस्ति सारसायन भक्तम् अपि प्रदेशस्य नाम किमपि अस्ति सारसायनानां विषयः देशः सारसायनानां विषयः देशः सारसायनानां विषयः देशः इति किमस्ति सारसायनभक्तम् इति सारसायनभक्तम् इति रूपं सारसायनभक्तम् इति रूपं सारसायनभक्तम् इति तत्रापि एवमेवं भवति इति अत्र सर्वेषां शब्दानां नपुंसकलिङ्गत्वम् अस्ति तत्रापि मनोरमाकारः वदति इह नपुंसकत्वं लोकात् लौकिकप्रयोगः एवं लोके प्रयोगः अस्ति इति कृत्वा तदनुवर्तते इति इह नपुंसकत्वं लोकात् इति नपुंसकत्वं लोकात् इति अस्ति अग्रिमं सूत्रं किमस्ति सो अस्य आदिरिति छन्दसः प्रगाथेषु इति अग्रिमं सूत्रं किमस्ति स अस्य आदिरिति छन्दसः प्रगाधेषु प्रगाधेषु अर्थात् तत्र किमस्ति सः अस्य आदिः इति छन्दसः प्रगाधेषु इति तत्र पदच्छेदः किं किमस्ति सः अस्य आदिः इति छन्दसः प्रगादेषु तत्र प्रगादशब्दस्य एवम् अर्थः अस्ति ऋद्वयम् आम्नातं पादावृत्या ऋत्रयं सम्पद्यते इति स च सम्प्रगाथ इति छन्दोगसूत्रे बहुवृचसूत्रे च प्रसिद्धम् संप्रगाथ इति शब्दः प्रगाथ शब्दः कुत्र प्रसिद्धं बहुवृच सूत्रे छन्दोग सूत्रे च वैदिक विषयः छन्दोग सूत्रे च प्रगाथ शब्दः प्रसिद्धः षष्टि एकवचन स्थाने सप्तमी बहुवचनम् आर्षम् इति तत्र तत्र वस्तुतः षष्टि एकवचनम् आवश्यकम् कुत्र सास्य देवतः इति छन्दसः प्रगाधेषु इति तत्र सप्तमी दृश्यते सप्तमी बहुवचनं दृश्यते वस्तुतः तत्र किम् आवश्यकं षष्टि एकवचनम् आवश्यकं प्रगाधस्य छन्दसः प्रगाधस्य सः अस्य आदिः इति छन्दसः प्रगाधस्य इति तस्मिन् अर्थे अण्प्रत्ययः भवति इत्यर्थः इत्युक्ते तस्य आशयः कः इति वदामि प्रथमान्त समर्थ छन्दोवाचि प्रातिपदिकात् छन्दसः छन्दोवाचि प्रातिपदिकात् छन्दसः षष्ट्यर्थे अस्य इत्यर्थे छन्दसः षष्ट्यर्थे अस्य इत्यर्थे प्रगाधः अभिधेयः अस्ति चेत् प्रगाधः अभिधेयः अस्ति चेत् प्रगाधो नाम पूर्वं मया प्रतिपादितं तत्र ऋग्द्वयं त्रयं वा तस्य पादावृत्ति आम्नातं भवति तत् प्रगाधे अभिधेये
अनादि प्रत्ययाः भवन्ति। उदाहरणेन इतोपि स्पष्टं भवति प्रगाथेषु किं भवति अनादि प्रत्ययाः भवन्ति इत्यर्थः। प्रगाथः इति कश्चन मन्त्रभागः अर्थात् ग्रुप् ऑफ किम्स मन्त्रभागः मन्त्राणां एकः ग्रुप् अस्ति तत्र प्रगाथः। यदा एकम् उदाहरणं पश्यामः पंक्तिः आदिः अस्य इति पांक्तः प्रगाथः पश्यतु पांक्तः इति एकः प्रगाथः मन्त्रभागः प्रगाथः पांक्तः मन्त्रभागः पांक्त इत्युक्ते किमस्ति प्रगाथः पंक्ति इति अस्ति पंक्ति पंक्ति छन्द छन्दः भवति चत्वारिंशत् अक्षराणि भवन्ति तत्र पंक्ति इति एक यदा गायत्री त्रिष्टुप इत्यादिकम् अस्ति खलु गायत्री अस्ति त्रिष्टुप अस्ति इत्यादि इत्यादि छन्दः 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 सः भवन्ति तत्र एवमेकः छन्दः एकः छन्दः अस्ति किमस्ति पंक्ति तत्र कति वर्णाः भवन्ति चत्वारिंशत् वर्णाः तर्हि पंक्तिः पंक्तिः छन्दस्का ऋक् आदिः तस्य प्रगाथस्य सः इति विग्रहवाक्यं किमस्ति पंक्ति छन्दस्का ऋक् आदिः यस्य पंक्ति छन्दस्का अत्र मनोरमायाम् अस्ति एतत् सर्वं पंक्ति छन्दस्का ऋक् आदिः यस्य प्रगाथस्य सः पांक्तः प्रगाथः इत्युच्यते इत्यर्थः। पंक्ति छन्दस्का पंक्ति छन्दस्य वर्तमान ऋक् आदिः यस्य अर्थात् एक प्रगाथ तस्य आदौ कीदृश ऋक् भवति पंक्ति छन्दस्का ऋक् भवति इति प्रगाथः प्रगाथस्य आदौ किं भवति एक ऋक् भवति तद् ऋक् कस्मिन् वृत्ते भवति कस्मिन् छन्दसि भवति पंक्ति छन्दसि भवति तर्हि पंक्ति छन्दस्का ऋक् आदिः यस्य प्रगाथस्य सः प्रगाथः पांक्तः पांक्तः तर्हि कथं कथं प्रक्रिया भवति पंक्ति एतत् प्रत्येक प्रक्रियाम् उक्त्वा समापयामि। पंक्ति बहुनां निद्रा आयाति इति मन्ये पंक्ति सु पंक्ति सु पंक्ति इति अण् प्रत्ययः भवति पंक्ति अण् प्रथमान्तशब्दः इति सुप्रत्ययः उक्तः पंक्ति इति पंक्ति इति शब्दः प्रातिपदिकं तस्मात् अण् प्रत्ययः पंक्ति आ आदिवृद्धि पांक्ति आ इकारस्य लोपः यस्य इति च इति पांक्त आ पांक्त सुप्रत्ययरुते पांक्तः तदेव पांक्तः इति रूपं भवति पांक्तः प्रगाथः इति तस्य वार्तिकं वयं श्वः पश्यामः इदानीं वयं अत्र समाप्तः।